इति षष्ठसर्गः रावणगृहावेक्षणम्। सुनिगामं विमानेषु निषन्नाकामरूपधृत् विचचारा पुनर्लकां लाघवेन समन्वितः। सुनिगामं विमानेषु निषन्नाकामरूपधृत् विचचार पुनर्लकां लाघवेन समन्वितः। आससाधादलक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन बाष्परेणाविसंवृतं रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनं समीक्षमानो भवनं सकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्यमभूषितैः विचित्राभिश्च कश्याभिः द्वारैश्च रुचिरैर्वृतं गजास्थितैर्महामात्रैः शूरैश्च विगतप्रसश्रमैः उपस्थितम् असंहार्यैः यैश्च नन्दनयायिभिः सिंहव्याघ्रतनुद्राणैः दान्तकाञ्चनराजतैः कोशवद्भिर्विचित्रैश्च सदा विचरितं रतैः बहुरत्नसमाकीर्णं परार्ध्यासनभाजनं महारथसमावासं महारथमहासनं दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वरावरणसम्राधैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्च वरसन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं वेरीमृतङ्गाभृतं सङ्गे घोषविनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं तदत्सस्स महाकपिः विराजमानं बभुषा गजाश्वत्थसङ्कुलं लङ्काभरणमित्येव सोमन्यतमहाकपिः चार हनुमान् तत्र रावणस्य समीपतः गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमानो यशन्द्रस्त प्रासादां च चारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत् बुभ्रुवे स्म महापार्श्वस्य वीर्यवान् अदमेघप्रतीकासं कुम्भकर्णनिवेशनं विभीषणस्य सतदा बुभ्रुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तदैव च भद्रदंशस्य सतदा बुभ्रुवे स महाकपिः सुखस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेस्म जगामहरियूतपः जम्बुमाले सुमालेश्च जगाम भवनं ततः रश्मिकेदोश्च भवनं सूर्यशत्रोस्तदैव च वज्रकायश्च तदा बुब्लुवे स महाकपिः धूम्राक्षस्य सम्पातेः भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च सुकनासस्य वक्रस्य शटस्य विकटस्य च रश्मकर्णस्य दंष्टस्य रोमसस्य च रक्षतः युद्धोन्मत्तस्य मत्यस्य ध्वजग्रीवस्य रक्षतः विद्युज्जिह्वेन्द्र जिग्वानां तथा अस्ति मुखस्य च करालस्य पिशासस्य सोनिताक्षस्य सैव हि क्रममानक्रमेणैव हनुमान् मारुतात्मजः देशु देशु महार्येषु भवनेषु महायशाः देशां रुद्धिमतां रुद्धिं तदर्शस्य महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससाधादलक्ष्मीमान् राक्षसेन्द्रनिवेशनं रावणस्योपसायिन्योः तदर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृतेक्षणाः सुलमुद्गर अस्ताश्च शक्तितोमरधारिणीः तदर्श विविधान् कुल्मां तस्य रक्षपतेर्गृहे राक्षसां च महाकायान् नानाप्रहरणोद्यतान् रत्नान् श्वेतान् सितांश्चापि हरितां च महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायां
ऐरावत समान युधि निघंद्रोन परसैन्यानां गृहे तस्मिन् तदर्शतः क्षरदश्च यथा मेघान श्रवदश्च यथा गिरीन् मेघस्तनिक निर्घोषान् दुर्धर्षान् समरे परैः सकष्टं वाहिनी तत्र जाम्बूनद परिष्कृताः तदर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः हेमजाल परिच्छन्नाः तरुणादित्यसन्निभाः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडा गृहाणि चान्यानि दारुपर्वतकानपि कानपि कामस्य गृहकं गृहकं रम्यं दिवा गृहकं एव च तदश्च राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिरार्णं तदश्च भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालं समावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिश्चाभिरत्नानां तेजसा रावणस्य च विरराजदत्तत्वे स्म रश्मिमानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च शुभ्राणि तदत्स हरियूतपः मद्वासवकृतक्लेदं क्लेदं मणिभाजनसङ्कुलं मनोरमम् असंभादं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्गादयुतम् इदं त्रिरत्नशतसङ्कुलं सुभ्यूढकक्षं हनुमान् प्रवीवेशमहागृहं प्रासादसङ्गादयुतं श्रीरत्नशतसङ्कुलं सुव्यूढकश्यं हनुमान् प्रविवेशमहागृहम् इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्यं चतुर्विंशत्यष्टिकायां गृहाण्डे रावणगृहावेक्षणं नाम षष्ठसर्गः।